श्रीमान् वेङ्कटनाथार्य कवितार्किकेसरी वेदान्ताचार्यवर्यो वेदविधत्तां सुधाहृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवोपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवोपास्महे विशुद्धविज्ञानघनस्वरूपम् विज्ञानविश्राणबद्धदीक्षं दयानिधिं देहवृतां शरण्यं देवं हयग्रीवं प्रपद्ये दिशन्तु मे देव सदा त्वदीया दयाद्रङ्गाञ्चिराकटाक्षाः सुभद्रेषु सामृतं सरस्वतीं संस्कृतकामधेनु विशेषवित्पारदेशनाथ विदग्धगोष्ठी समराङ्गनेषु जिगेषु मे कवितार्केन्द्रान् जिह्वाग्रमादमभिधेया व्याख्यामुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीकेन षण्णामो न श्रीरमदुर्दयं च प्लवयं नामाविर्भूया जनकमहिमा मानसे वागधीशः व्याख्यामुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीकेन षण्णः अम्लान श्रीरमदुर्दयं च प्लवयं नामाविर्भूया जनकमहिमा मानसे वागधीशः कति and kada இது ரெண்டுத்தையும் படிக்கலாம். kada when, okay, kada when, kati how many, okay, படிங்க. ஆன்சர் வந்து சாயம். படிங்க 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 படிக்கட்டும். பிரார்த்தனை ललना कदा गृहं गच्छन्ति ललना सायं गृहं गच्छन्ति गच्छन्ति या गच्छति स्वामी गच्छति बालकाः कदा पठन्ति बालकाः प्रातः पठन्ति श्रीमिकाः कदा खनन्ति श्रीमिकाः प्रतिदिनं खनन्ति तत्र कति मृगाः सन्ति तत्र 4 मृगाः सन्ति कति बालकाः नमन्ति 3 बालकाः नमन्ति कति बालकाः गच्छन्ति 3 बालकाः गच्छन्ति कति छात्राः कति बालकाः कति छात्राः विद्यालयं गच्छन्ति कति छात्राः विद्यालयं गच्छन्ति धन्यवादः अडी कदा when ललना कदा गृहं गच्छति ललना सायं गृहं गच्छति बालकाः कदा पठन्ति बालकाः प्रातः पठन्ति श्रमिका कदा खनन्ति श्रमिका प्रतिदिनं खनन्ति कति how many तत्र कति मृगाः सन्ति तत्र 4 मृगाः सन्ति कति बालकाः नमन्ति 3 बालकाः नमन्ति कति बालकाः गच्छन्ति 4 बालकाः गृहं गच्छन्ति कति छात्राः चतुष्टः बालिकाः गच्छन्ति कति छात्राः विद्यालयं गच्छन्ति 100 छात्राः विद्यालयं गच्छन्ति
ललना कदा गृहं गच्छति? ललना सायं गृहं गच्छति। बालकाः कदा पठन्ति? बालकाः प्रातः पठन्ति। श्रमिकाः कदा खनन्ति? श्रमिकाः प्रतिदिनं खनन्ति। तत्र कति मृगाः सन्ति? तत्र 4 मृगाः सन्ति। कति बालकाः नमन्ति? 3 बालकाः नमन्ति। कति बालिकाः गच्छन्ति? 4 बालिकाः गच्छन्ति। कति छात्राः विद्यालयं गच्छन्ति? 100 छात्राः विद्यालयं गच्छन्ति। कदा ललना कदा गृहं गच्छति? सायं गृहं गच्छन्ति। बालकाः कदा पठन्ति? बालकाः प्रातः पठन्ति। श्रमिकाः कदा खनन्ति? श्रमिकाः प्रतिदिनं खनन्ति। कति? How many? तत्र कति मृगाः सन्ति? तत्र 4 कति बालकाः मनन्ति? 3 मनन्ति। कति बालिकाः गच्छन्ति? 4 बालिकाः गच्छन्ति। कति छात्राः विद्यालयं गच्छन्ति? 100 छात्राः विद्यालयं गच्छन्ति। धन्यवादः। ललना कदा गृहं गच्छन्ति? ललना सायं गृहं गच्छन्ति। स्वामी हलो गच्छन्ति इल्ल गच्छति ललना कदा गृहं गच्छति? ललना सायं गृहं गच्छति। बालकाः कदा पठन्ति? बालकाः प्रातः पठन्ति। श्रमिकाः कदा खनन्ति? श्रमिकाः प्रतिदिनं खनन्ति। कति सनिता तत्र 4 मृगाः कति बालकाः नमन्ति। 3 बालकाः नमन्ति। कति बालिकाः गच्छन्ति? 4 बालिकाः गच्छन्ति। कति छात्राः विद्यालयं गच्छन्ति? 100 छात्राः विद्यालयं गच्छन्ति। धन्यवादः। कति when ललना कदा गृहं गच्छति? ललना
ललना सायं गृहं गच्छति बालकः कदा पठन्ति बालकः प्रातः पठन्ति शिमिका कदा शिमिका कदा कथन्ति शिमिकाः प्रतिदिनं कणन्ति कति how many तत्र कति मृगाः सन्ति तत्र 4 मृगाः सन्ति कति बालकाः नमन्ति 3 बालकाः नमन्ति कति बालिकाः गच्छन्ति 7 बालिकाः गच्छन्ति कति छात्राः विद्यालयं गच्छन्ति 100 छात्राः विद्यालयं गच्छन्ति कथा when ललना कथा गृहं गच्छति ललना सायं गृहं गच्छति बालकाः कथा पठन्ति बालकाः प्रातः पठन्ति श्रमिकाः कथा कणन्ति श्रमिकाः प्रतिदिनं कणन्ति कति how many तत्र कति मृगाः सन्ति तत्र 4 मृगाः सन्ति कति बालिकाः नमन्ति 3 बालकाः नमन्ति कति बालिकाः गच्छन्ति 7 बालिकाः गच्छन्ति कति छात्राः विद्यालयं गच्छन्ति 100 छात्राः विद्यालयं गच्छन्ति तत्त्वं कः अस्ति अहं बालकः अस्मि त्वं का असि त्वं बालकः अहं बालकः अस्मि तत्त्वं किम् असि अहं मित्रम् अस्मि त्वं किं यच्छसि अहं भोजन यच्छामि त्वं किं पठसि अहं श्लोकं पठामि त्वं किं लिखसि अहं पाठं लिखामि त्वं कुत्र गच्छसि अहं आपणं गच्छामि त्वं कुत्र पश्यसि
अहं चित्रं पश्यामि त्वं कुत्र धावसि अहं तत्र धावामि धन्योऽस्मि अहं बालकः अस्मि त्वं का असि अहं बालिका अस्मि त्वं किम् असि अहं मित्रम् अस्मि त्वं किं यच्छसि अहं भोजनं यच्छामि त्वं किं पठसि अहं श्लोकं पठामि त्वं किं लिखसि अहं पाठं लिखामि त्वं कुत्र गच्छसि अहम् आपणं गच्छामि त्वं कुत्र पश्यसि अहं चित्रं पश्यामि त्वं कुत्र धावसि अहं तत्र धावामि त्वं कः असि अहं बालकः अस्मि त्वं का असि अहं बालिका अस्मि त्वं किम् असि अहं मित्रम् अस्मि त्वं किं यच्छसि अहं भोजनं यच्छामि त्वं किं पठसि अहं श्लोकं पठामि त्वं किं लिखसि अहं पाठं लिखामि त्वं कुत्र गच्छसि अहम् आपणं गच्छामि त्वं कुत्र पश्यसि अहं चित्रं पश्यामि त्वं कुत्र धावसि अहं तत्र धावामि धन्योऽस्मि त्वं अहं you and I त्वं किम् असि अहं बालकः अस्मि त्वं का असि अहं बालिका अस्मि त्वं किम् असि अहं मित्रम् अस्मि त्वं किं यच्छसि अहं भोजनं यच्छामि त्वं किं पठसि अहं श्लोकं पठामि त्वं किं लिखसि अहं पाठं लिखामि त्वं कृत यच्छसि अहम् आपणं गच्छामि त्वं पश्यसि अहं चित्रं पश्यामि त्वं धावसि अहं तत्र धावामि धन्योऽस्मि त्वं का असि अहं बालकः अस्मि त्वं का असि अहं बालिका अस्मि त्वं किम् अस्ति अहं मित्रम् अस्मि त्वं किं यच्छसि अहं भोजनं यच्छामि त्वं किं पठसि अहं श्लोकं पठामि त्वं किं लिखसि अहं पाठं लिखामि त्वं कुत्र गच्छसि अहम्
आपणं गच्छामि त्वं कुत्र पश्यसि अहं चित्रं पश्यामि त्वं कुत्र धावसि अहं तत्र धावामि அடியன் இப்போ கேஷவ் வாசிங்கோ அதுக்கப்புறம் அனந்தன் வாசிக்கலாம் அடியன் त्वं कः असि अहं बालकः अस्मि त्वं का असि अहं बालिका अस्मि त्वं किम् असि अहं मित्रम् अस्मि त्वं किं यच्छसि अहं भोजनं यच्छामि त्वं किं पठसि अहं श्लोकं पठामि त्वं किं लिखासि अहं पाठं लिखामि त्वं कुत्र गच्छामि अहम् आपणं गच्छामि त्वं कुत्र पश्यसि अहं चित्रं पश्यामि त्वं कुत्र धावसि अहं तत्र धावामि त्वं कः असि अहं बालकः अस्मि त्वं का असि अहं बालिका अस्मि त्वं किम् असि अहं मित्रम् अस्मि त्वं किं यच्छसि अहं भोजनं यच्छसि त्वं किं पठसि अहं लोकं पठामि त्वं किं लिखसि अहं पाठं लिखामि त्वं कुत्र गच्छसि अहम् आपणं गच्छामि त्वं कुत्र पश्यसि अहं चित्रं पश्यामि त्वं कुत्र धावसि अहं तत्र धावामि धन्यवाद இது கதா கதம் கத்தி அப்புறம் வாசிக்கிட்ட திருப்பி கதா கதம் ரெண்டுத்தையும் வாசிக்கிற त्वं कदा भोजनं खादसि अहं प्रातः भोजनं खादामि त्वं कदा त्वं कदा उद्यानं गच्छसि त्वम् अहं सायं उद्यानं गच्छामि त्वं कदा उद्यानं गच्छसि अहं सायं उद्यानं गच्छामि त्वं कदा नमसि देवं नमामि त्वं कथं तरसि अहं शनैः तरामि त्वं कथं धावसि अहं वेगेन धावामि त्वं कथं पिबसि अहं शीघ्रं पिबामि अडियन् धन्योऽस्मि अडियन् कदा when त्वं कदा भोजनं खादसि अहं प्रातः भोजनं खादामि त्वं कदा
उद्यानं गच्छसि अहं सायम् उद्यानं गच्छामि त्वं कदा देवं नमसि अहं प्रतिदिनं देवं नमामि त्वं कथं तरसि अहं शनैः तरामि त्वं कथं धावसि अहं वेगेन धावामि त्वं कथं पिबसि अहं शीघ्रं पिबामि त्वं कदा भोजनं खादसि अहं प्रातः भोजनं खादामि त्वं कदा उद्यानं गच्छसि अहं सायम् उद्यानं गच्छामि त्वं कदा देवं नमसि अहं प्रतिदिनं देवं नमामि त्वं कथं तरसि अहं शनैः तरामि त्वं कथं धावसि अहं वेगेन धावामि त्वं कथं पिबसि अहं शीघ्रं पिबामि त्वं कदा भोजनं खादसि अहं प्रातः भोजनं खादामि त्वं कदा उद्यानं गच्छसि अहं सायम् उद्यानं गच्छामि त्वं कदा देवं नमसि अहं प्रतिदिनं देवं नमामि त्वं कथं तरसि अहं शनैः तरामि त्वं कथं धावसि अहं वेगेन धावामि त्वं कथं पिबसि अहं शीघ्रं पिबामि त्वं कदा भोजनं खादसि अहं प्रातः भोजनं खादामि त्वं कदा उद्यानं गच्छसि अहं सायम् उद्यानं गच्छामि त्वं कदा देवं नमसि अहं प्रतिदिनं देवं नमामि कथं त्वं कथं तरसि अहं शनैः तरामि त्वं कथं धावसि अहं वेगेन धावामि त्वं कथं पिबसि अहं शीघ्रं पिबामि धन्यवाद त्वं कदा भोजनं कदा भोजनं खादसि त्वं कदा भोजनं खादसि अहं प्रातः भोजनं खादामि त्वं कदा उद्यानं गच्छसि अहं सायम् उद्यानं गच्छामि त्वं कदा देवं
नमसि अहं प्रतिदिनं देवं नमामि कथं त्वं कथं तरसि अहं शनैः तारामि त्वं कथं धावसि अहं वेगेन धावामि त्वं कथं पिबसि अहं शीघ्रं पिबामि कथा त्वं कथा भोजनं अहं प्रातः भोजनं खादामि त्वं कथा उद्यानं गच्छसि अहं सायम् उद्यानं गच्छामि त्वं कथा देवं नमसि अहं प्रतिदिनं देवं नमामि कथं हौ त्वं कथं तरसि अहं शैनैः तरामि त्वं कथं धावसि अहं वेगेन धावामि त्वं कथं पिबसि अहं शीघ्रं पिबामि कति पुष्पाणि पश्यसि त्वं कति पुष्पाणि पश्यसि अहम् एकं पुष्पं पश्यामि त्वं कति पात्राणि आनयसि अहं 3 पात्राणि आनयामि त्वं कति फलानि क्षिपसि अहं 4 फलानि क्षिपामि अडियन् धन्योस्मि अडि कति how many त्वं कति पुष्पाणि पश्यसि अहम् एकं पुष्पं पश्यामि त्वं कति पात्राणि आनयसि अहं 3 पात्राणि आनयामि त्वं कति फलानि क्षिपसि अहं 4 फलानि क्षिपामि धन्योस्मि त्वं कति पुष्पाणि पश्यसि अहम् एकं पुष्पं पश्यामि त्वं कति पात्राणि आनयसि अहं 3 पात्राणि आनयामि त्वं कति फलानि क्षिपसि अहं 4 फलानि क्षिपामि अनन्तरं शेषश्री वासिकलामा how many कति पुष्पाणि पश्यसि अहम् एकं पुष्पं पश्यामि त्वं कति पात्राणि आनयसि अहं 3 पात्राणि आनयामि त्वं कति फलानि
क्षिपसि अहं 4 फलानि क्षिपामि अरे कति त्वं कति पुष्पाणि पश्यसि अहम् एकं पुष्पं पश्यामि त्वं कति पात्राणि आनयसि अहं 3 पात्राणि आनयामि त्वं कति फलानि क्षिपसि अहं 4 फलानि क्षिपामि धन्योऽस्मि அடியன் மாதவ் வாசிக்கலாம். अरे त्वं कति पुष्पाणि पश्यसि अहम् एकं पुष्पं पश्यामि त्वं कति पात्राणि आनयसि अहं 3 पात्राणि आनयामि त्वं कति फलानि क्षिपसि अहं 4 फलानि क्षिपामि कति how many त्वं कति पुष्पाणि पश्यसि अहम् एकं पुष्पं पश्यामि त्वं कति पात्राणि क्षिपसि अहं 3 पात्राणि क्षिपामि त्वं कति फलानि आनयसि अहं 4 फलानि आनयामि धन्योऽस्मि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् सर्वस्तर्वदुर्गाणि सर्वो भद्राणि पश्यतु सर्वकामानवाप्नोतु सर्वत्र नन्दतु ओम शान्ति शान्ति शान्तिः धन्यवादः शुभरात्रिः पुनर्मिलामः।